नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषा द्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखंड धीगोचरः मिथ्या बंध विधूननेन परमानंदैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्म व्यवस्थोपपादनावसरे न्यायामृतकारैः कृतानां केषाञ्चिदाक्षेपाणां समाधानम् अस्माभिः गतकक्ष्यायां दृष्टमासीत्। कीदृशाः प्रश्नाः इत्युक्ते वृत्त्युपरक्तचैतन्यम् इति व्यवहारो वर्तते। चैतन्यस्य वृत्त्युपरक्तत्वं नाम किम् इति प्रश्नं कृत्वा वृत्तिप्रतिबिम्बितत्वं वृत्त्युपरक्तत्वम् इति वक्तुं न शक्यते। यतो हि प्रतिबिम्बनोपाधिः प्रकृतस्थले अन्तःकरणं तस्य च उद्भूतरूपवत्वं नास्ति। किंच चैतन्यस्य प्रतिबिम्बितत्वं वर्तते तस्यापि रूपवत्वं नास्ति। तर्हि नीरूपस्य चैतन्यस्य नीरूपे अन्तःकरणे कथं प्रतिबिम्बः इत्यादि प्रश्नाः अस्माभिः गतकक्ष्यायां दृष्टाः आसन्। अन्ते इदमपि चिन्तितं यत् यत्र पदार्थस्य चैतन्य प्रतिबिंब ग्रहण योग्यत्वं नास्ति तत्रैव तदाकार वृत्तिरपेक्षिता सा च वृत्तिः चैतन्यस्य प्रतिबिंबं गृह्णाति। यत्र तु वेद्यस्य पदार्थस्य स्वच्छत्वात् स्वत एव प्रतिबिंबग्राहकत्वं वर्तते यथा सुखादेः, तादृशस्थले सुखाकारा अन्या काचिदन्तःकरणवृत्तिर्नापेक्षिता। सुखरूपा अन्तःकरणवृत्तिरपि चैतन्यस्य प्रतिबिम्बं ग्रहीतुं प्रभवति। इति एतावत् पर्यन्तम् अस्माभिः गतकक्ष्यायां दृष्टमासीत्। अद्य अन्यः एकः प्रश्नः वर्तते। अयं प्रश्नः प्राक् क्वचित् आगतः एव, किन्तु शब्दान्तरेण स एव प्रश्नः न्यायामृतकारैः क्रियते। कः प्रश्नः इत्युक्ते घटेन्द्रियसन्निकर्षो वर्तते। घटे रूपम् अपि वर्तते, रसोऽपि वर्तते, गन्धोऽपि वर्तते, इमे सर्वे गुणाः सन्ति। तथापि इन्द्रियसन्निकर्षः घटे वर्तते, मनस्सन्निकर्षोऽपि घटे वर्तते, तद्वारा चैतन्यसम्बन्धोऽपि घटे वर्तते। किन्तु तादृशस्थले वृत्त्यवच्छिन्नचैतन्येन वा घटः प्रकाश्यते, घटगतं रूपं च प्रकाश्यते। गन्धः रसः इत्येतत् सर्वं कुतो न प्रकाश्यते इति प्रश्नः न्यायामृतकारैः क्रियते। वस्तुतः अयं प्रश्नः न कर्तव्यः। यतो हि सर्वेषामपि मते यद्ययं दोषः तर्हि अयं सर्वेषां मते वर्तते। चक्षुस्सन्निकर्षः घटेन सह वर्तते,
तर्हि सन्निकर्षः घटे वर्तते इत्युक्ते गन्धरूपरसादीनाम् आश्रये घटे इन्द्रियसंयोगः वर्तते, तर्हि तेन इन्द्रियेण रूपमेव प्रकाश्यते न रसः इति कुतः इति प्रश्नः नैयायिकानां सविधे क्रियते चेत् तैः किमुत्तरं वक्तव्यम्? तत्र गन्धादीनां तादृशस्वभावः, गन्धे चक्षुर्ग्राह्यत्वं नास्ति इति गन्धस्य स्वभावः, चक्षुषः रूपग्रहणसामर्थ्यं वर्तते इति चक्षुषः स्वभावः। तर्हि एतादृशस्थले स्वभाव एव नियामकः इति अवश्यं स्वीकर्तव्यं वर्तते इति समाधानम् अत्र सिद्धिकारैः क्रियते। पश्यन्तु, पङ्क्तिं पठामि। न च आश्रयसम्बन्ध अविशेषेऽपि रूपाकारावृत्तिः न गन्धाद्याकारा इति कुतः इति प्रश्नः। आश्रयसम्बन्ध अविशेषेऽपि रूपरसगन्धादिगुणानाम् आश्रयः यत् द्रव्यं तेन सह इन्द्रियसन्निकर्षः वर्तते, तद्वारा मनस्सन्निकर्षो वर्तते, तद्वारा चैतन्यसम्बन्धोऽपि वर्तते। इदानीं नैयायिकानां मते इन्द्रियसन्निकर्षः पर्याप्तः, किन्तु अस्माकम् उपरि यदा दोषारोपणं क्रियते तदानीम् इदमपि तत्र ज्ञातव्यमेव यत् इन्द्रियसन्निकर्षः यत्र वर्तते तत्र चैतन्यसम्बन्धोऽपि वर्तते। सन्निकर्षः कुत्र वर्तते? रूपरसगन्धादीनां गुणानाम् आश्रये द्रव्ये सन्निकर्षो वर्तते, चैतन्यसम्बन्धो वर्तते। तथापि तादृशद्रव्याकारा वृत्तिर्जायते, रूपाकारा च वृत्तिर्जायते, गन्धाकारा वृत्तिस्तु न जायते। कुतः इति प्रश्नः। पूर्वोक्तरीत्या इदं कीदृशं स्थलम् इत्युक्ते यत्रोभयोः समो दोषः परिहारोऽपि तादृशः न एकः पर्यनियोक्तव्यः तादृगर्थविचारणे। अयं प्रश्नः सर्वेषां मते वर्तते। चक्षुस्सन्निकर्षः घटे वर्तते चेत् घटे रूपमपि अस्ति, गन्धोऽपि अस्ति, रसः अपि अस्ति, तर्हि चक्षुषा रूपमेव कुतः गृह्यते इत्युक्ते फलबलकल्पे स्वभाव एव शरणम्। इन्द्रियाणां विषयाणां स्वभावः अत्र नियामको वर्तते। कुतः रूपाकारावृत्तिरेव जायते, गन्धाकारावृत्तिर्न जायते? स्वभावस्तत्र नियामकः इति सिद्धिकारैः उत्तरम् उच्यते। पश्यन्तु, न च आश्रयसम्बन्ध अविशेषेऽपि रूपाकारा वृत्तिः न गन्धाद्याकारा इति कुतः इति न च वाच्यम्। उत्तरं किं? यथा तव, यथा तव मते, यथा तव चाक्षुषज्ञाने आश्रयसम्बन्ध अविशेषेऽपि न गन्धो विषयः, तथा अस्माकम् अपि चक्षुर्द्वारकवृत्तौ न गन्धाद्याकारत्वम्। तत्र चक्षुर्द्वारा या वृत्तिर्बहिर्गच्छति तत्र रूपमेव विषयः, गन्धो न विषयः। यत्र तु घ्राणेन्द्रियद्वारकवृत्तिः वर्तते तत्र गन्धः विषयः। तत्र किं कारणम् इत्युक्ते स्वभाव एव नियामकः इति उच्यते। इन्द्रियविषयसम्बन्धानां स्वभावस्य नियामकस्य समानत्वात् तव मतेऽपि स्वभावः एव शरणीकर्तव्यः, मयापि स्वभाव एव शरणीकर्तव्यः। अयमेकः प्रश्नो जातः। इदानीम् अन्यः प्रश्नः। पूर्वोक्तरीत्या प्रश्नानां परस्परं कोऽपि सम्बन्धो नास्ति, एकस्य अनन्तरम् एकः एकः प्रश्नः क्रियमाणः अस्ति। इतः परं कः प्रश्नः इत्युक्ते सर्वत्रापि उक्तं दृश्यत्वे आध्यासिकसम्बन्धस्तन्त्रम् इति। एतावतापि बहुवारम् आगतम्। प्रकाशकस्य चैतन्यस्य प्रकाश्येन वेद्येन वस्तुना सह आध्यासिकसम्बन्धः अवश्यम् अपेक्षितः इति उक्तम्। तर्हि इदानीं कीदृशः प्रश्नः क्रियते इत्युक्ते विषयचैतन्ययोः अयम् आध्यासिकः सम्बन्धः पूर्वमेव वर्तते। विषयाधिष्ठानं चैतन्यं विषयस्य उपादानं, तत्र विषयः अध्यस्तो वर्तते, आध्यासिकतादात्म्यसम्बन्धेन विषयः चैतन्ये वर्तते। तर्हि अयं सम्बन्धस्तु पूर्वमेव वर्तते। दृश्यत्वप्रयोजकः सम्बन्धः आध्यासिकतादात्म्यं तच्च पूर्वमेव वर्तते। वृत्तेः का अपेक्षा इति। वृत्त्या सह सम्बन्धः सम्पाद्यते वा? न, सः सम्बन्धः पूर्वमेव वर्तते। यतोहि विषयाधिष्ठानं चैतन्यं विषयस्य उपादानं, तर्हि उपादानोपादेययोः तादात्म्यं सम्बन्धः वर्तते।
किन्तु प्रकृतस्थले अस्मद्रीत्या विषयस्य मिथ्यात्वात् विषयस्य चैतन्येन सह यत् तादात्म्यं तत्तु आध्यासिकम्। तत्र विप्रतिपत्तिर्भवतु नाम, किन्तु अस्माकं मतं तु इदमेव। तर्हि आध्यासिकतादात्म्यसम्बन्धः विषयचैतन्ययोः पूर्वमेव वर्तते चेत् वृत्तेः वैयर्थ्यमेव। वृत्तिः किमर्थम् अपेक्षिता? किं वृत्त्या सह सम्बन्धः सम्पाद्यते? न, वृत्तेः पूर्वमपि सः सम्बन्धो वर्तते इति प्रश्नः। समाधानं किं? वृत्तेः पूर्वं सः सम्बन्धः वर्ततां नाम तावता किं विषयाधिष्ठानं चैतन्यं विषयं प्रकाशयति इत्येतावानेव अर्थः स्यात्। विषयस्य तदधिष्ठान चैतन्यस्य च परस्परम् आध्यासिकतादात्म्यसम्बन्धः पूर्वं वर्तते चेदपि तावता जीवेन विषयः ज्ञातुं शक्यते वा? जीवेन विषयः ज्ञातव्यः चेत् तत्र विषयस्य प्रकाशकं यत् चैतन्यं तेन चैतन्येन सह अभेदः जीवस्य भवेत्। इदानीं विषयः विषयावच्छिन्न चैतन्य अध्यस्तः, न तु जीवचैतन्य अध्यस्तः। तर्हि जीवेन कथं सः विषयः ज्ञातुं शक्यते? मया घटो ज्ञायते इति वक्तव्यं चेत् स्वस्मिन् अध्यासः वक्तव्यः किल? स्वस्मिन् अध्यासः न वक्तुं शक्यते चेत् यत्र अध्यासो वर्तते तेन सह मया ऐक्यं प्राप्तव्यं। तच्च ऐक्यं वृत्तिद्वारा एव सम्भाव्यते। यतोहि उपाध्योः एकदेशस्थत्वं सम्पादनीयं चेत् तदर्थम् अन्तःकरणं विषयदेशं प्रति गच्छेदेव। एवं रूपेण वृत्तेः उपयोगः अस्ति। यद्यपि विषय तदधिष्ठान चैतन्ययोः आध्यासिक सम्बन्धः वृत्तेः पूर्वमेव वर्तते, तथापि जीवेन विषयः ज्ञातव्यः चेत् वृत्तेः अपेक्षा अस्ति इति तत्र समाधानम् उच्यते। ननु आध्यासिक संबंधः वृत्तेः पूर्वमप्यस्त्येव। आध्यासिक संबंधः कयोः? विषय विषयावच्छिन्न चैतन्ययोः, विषय तदधिष्ठान चैतन्ययोः आध्यासिक संबंधः वृत्त्यनन्तरं जायते इति न, वृत्तेः पूर्वम् अस्त्येव। अन्यस्तु उपरागः न दृश्यत्वे तन्त्रम्। दृश्यत्वे प्रयोजक संबंधः कः इत्युक्ते अयं संबंधः एव। आध्यासिक तादात्म्यम् इति यः संबंधः स एव दृश्यत्वे तन्त्रम्। अन्यः कोऽपि उपरागः दृश्यत्वं न प्रयोजयति। अन्यस्तु उपरागः न दृश्यत्वे तन्त्रम् इति किं तदर्थया वृत्त्या? तदर्थया वृत्त्या किं कर्तव्यमस्ति? वृत्तेः का अपेक्षा इति प्रश्नः। इति चेत् न, जीवचैतन्यस्य अधिष्ठानचैतन्यस्य च केषुचित् पुस्तकेषु जीवचैतन्यस्य अधिष्ठानचैतन्यस्य वा इति मुद्रितम् अस्ति। वाकारः तत्र नापेक्षितः, चकारः अपेक्षितः। जीवचैतन्यस्य अधिष्ठानचैतन्यस्य च अभेदाभिव्यक्त्यर्थत्वात् वृत्तेः। वृत्तिस्तत्र अभेदाभिव्यक्त्यर्थः वर्तते। यच्चैतन्यं पूर्वमेव विषयं भासयद्वर्तते तेन चैतन्येन सह जीवस्य अभेदो भवति चेदेव जीवेन सह विषयः प्रकाश्यते। अन्यथा मया इदं विदितम् इति सम्बन्धावभासो न स्यात्। ब्रह्मणा सर्वं ज्ञायते इत्येव स्यात्। मया ज्ञायते इति वक्तव्यं चेत् अभेदाभिव्यक्तिः अपेक्षिता। जीवस्य विषय चैतन्येन सह अभेद अभिव्यक्त्यर्थं तत्र वृत्तेः अपि अपेक्षा अस्ति। पश्यन्तु, तदेव समाधानम्। इति चेत् न, जीवचैतन्यस्य अधिष्ठानचैतन्यस्य च अभेदाभिव्यक्त्यर्थत्वात् वृत्तेः। अन्यथा मया इदं विदितम् इति सम्बन्धावभासो न स्यात्। किन्तु भवति तर्हि तत्र वृत्तिद्वारकः, वृत्तिद्वारा अभेदाभिव्यक्तिर्भवति इति अवश्यं वक्तव्यम्। अयमेकः प्रश्नः जातः। इतः परं कः प्रश्नः इत्युक्ते जीवचैतन्यस्य असङ्गत्वं प्राक् प्रतिपादितम्। तर्हि पूर्वपक्षी वदति जीवचैतन्यस्य यदि असङ्गत्वं वर्तते तर्हि ब्रह्मणः सुतराम् असङ्गत्वं स्यादेव। ब्रह्मचैतन्यं तु निश्चयेन असङ्गम्। जीवचैतन्यस्यैव असङ्गत्वं त्वया पूर्वं निरूपितम्। तर्हि जीवचैतन्यस्य यदि असङ्गत्वं वर्तते तर्हि ब्रह्मचैतन्यस्य सुतराम् असङ्गत्वं वर्तते। तर्हि ब्रह्मचैतन्यस्य असङ्गत्वं वर्तते चेत् ब्रह्मणः सर्वज्ञत्वं निरूपयितुं न शक्यते। सर्वज्ञत्वं निरूपयितुं न शक्यते इत्युक्ते
स्वतः सर्वज्ञत्वं निरूपयितुं न शक्यते। ब्रह्मणः सर्वज्ञत्वं निरूपणीयं चेत् मायारूपः उपाधिः अपेक्षितो भवति। स्वतः ब्रह्म सर्वज्ञं न भवितुमर्हति। कुतः? ब्रह्मणः असङ्गत्वात्। सर्वविषयकज्ञानं वा सर्वविषयकज्ञानवत् ब्रह्म इति वा वक्तव्यं। सर्वज्ञत्वं ब्रह्मणि निरूपणीयं चेत् मायारूपः उपाधिरपेक्षितः। यतो हि ब्रह्म तु असङ्गं। ब्रह्मणा सर्वोऽपि विषयः ज्ञातव्यः चेत् कश्चित् सम्बन्धः अपेक्षितः खलु। सम्बन्धः केन कर्तव्यः? मायावृत्त्या कर्तव्यः। स्वतः ब्रह्म असङ्गम्। ब्रह्मणः विषयेण सह सङ्गः वक्तव्यः चेत् मायारूपः उपाधिरपेक्षितः। तर्हि स्वतः सार्वज्ञं ब्रह्मणः नास्ति। स्वतः सर्वज्ञत्वं ब्रह्मणः नास्ति, किन्तु औपाधिकं सर्वज्ञत्वं ब्रह्मणो वर्तते इति पूर्वपक्षः अत्र अस्ति। पश्यन्तु। ननु जीवचैतन्यस्य असङ्गत्वे ब्रह्मचैतन्यं सुतराम् असङ्गम्, तथा च मायोपाधिकविषयोपरागत्वात् स्वतः सार्वज्ञं न स्यात्। ब्रह्मणः स्वतः सर्वज्ञत्वं न स्यात्। कुतः? मायोपाधिकविषयोपरागत्वात् इति। मायोपाधिकः विषयोपरागः यस्य ब्रह्मणः तत् ब्रह्म मायोपाधिकविषयोपरागम्। तस्मिन् ब्रह्मणि मायोपाधिकविषयोपरागत्वं वर्तते। यतः ब्रह्मणि मायोपाधिकविषयोपरागत्वं वर्तते, अतः औपाधिकमेव सर्वज्ञत्वं, न तु स्वतः सर्वज्ञत्वम् इति प्रश्नकर्तुः आशयो वर्तते। ननु जीवचैतन्यस्य असङ्गत्वे ब्रह्मचैतन्यं सुतराम् असङ्गम्, तथा च मायोपाधिकविषयोपरागत्वात् स्वतः सार्वज्ञं न स्यात्। ब्रह्मणः इति अस्माभिः मनसि स्थापनीयं। ब्रह्मणः स्वतः सार्वज्ञं न स्यात् इति प्रश्नः। तत्र अवान्तरशङ्का एका कर्तुं शक्यते। का शङ्का इत्युक्ते, ब्रह्मणः सर्वोपादानत्वं वर्तते न वा? ब्रह्म सर्वस्यापि प्रपञ्चस्य उपादानमेव। ब्रह्मणः सर्वोपादानत्वं श्रुतिसिद्धं वर्तते। श्रुत्या ब्रह्मणः सर्वोपादानत्वम् उक्तमेव। तर्हि ब्रह्म सर्वोपादानम्। तर्हि ब्रह्म सर्वोपादानमिति कृत्वा उपाधिं विना एव प्रपञ्चं भासयितुं न शक्नोति वा? ब्रह्मणः यदि सर्वोपादानत्वं वर्तते, तर्हि सर्वेण सह तादात्म्यसम्बन्धो वर्तते इत्याशयः। ब्रह्मणः यदि सर्वोपादानत्वं वर्तते, तर्हि सर्वेण सह ब्रह्मणः तादात्म्यं वर्तते इत्याशयः। तर्हि ब्रह्मणः सर्वेण सह तादात्म्यं वर्तते चेत् मायां विना एव ब्रह्मणः सम्बन्धस्तु आगतः। तर्हि मायोपाधिकः विषयोपरागः इति कुतः? ब्रह्मणः उपादानत्वप्रयुक्तः एव विषयोपरागः वर्तते। तर्हि ब्रह्मणः मायोपाधिं विनापि सर्वज्ञत्वं निरूपयितुं शक्यते किल इति मध्ये अवान्तरशङ्का केनचित् कर्तुं शक्यते। तस्याः शङ्कायाः समाधानं पूर्वपक्षिणा क्रियते अग्रे, किन्तु अवान्तरशङ्का सम्यक् ज्ञातव्या। तेन पूर्वपक्षिणा किमुक्तं? ब्रह्मणः स्वतः सर्वज्ञत्वं नास्ति। कुतः? ब्रह्मणः विषयोपरागः मायोपाधिकः वर्तते। तत्र शङ्का क्रियते, मायोपाधिकः विषयोपरागः इति कुतः? ब्रह्मणः उपादानत्वं वर्तते चेत् तादात्म्यसम्बन्धः सर्वेण सह वर्तते एव। तर्हि मायोपाधिकः विषयोपरागः न, किन्तु स्वतः एव विषयोपरागः वर्तते। स्वतः एव विषयोपरागः वर्तते चेत् स्वतः सर्वज्ञत्वं कुतो न सम्भवति इति मध्ये शङ्का। पश्यन्तु। न च वाच्यमिति अन्ते योजनीयं। प्रथमं शङ्का कथं? ब्रह्म सर्वोपादानत्वात् उपाधिं विनैव स्वस्वरूपवत् स्वाभिन्नं जगत् अवभासयति। ब्रह्म सर्वोपादानं, तर्हि ब्रह्म स्व अभिन्नं जगत्, तादात्म्यं नाम अभेदसम्बन्धः, स्वाभिन्नं जगत् मायोपाधिं विना अपि अवभासयति। तर्हि स्वतः सर्वज्ञत्वं कुतः नास्ति इति उच्यते? अस्ति एव किल इति न च वाच्यम् इति पूर्वपक्षी मन्यते। कुतः?
ब्रह्मणः उपादानत्वं वर्तते इत्युक्ते किं वर्तते इति विकल्पं कृत्वा दूषयति। ब्रह्मणः सर्वोपादानत्वं वर्तते इति सम्यक्, किन्तु उपादानत्वं कीदृशं विवक्षितमस्ति? उपादानत्वं तावत् विशिष्टनिष्ठं परिणामित्वम् इति न वक्तुं शक्यते। पश्यन्तु, माया विशिष्टं चैतन्यं परिणाम्युपादानम्। ब्रह्मणः उपादानत्वं वक्तव्यं चेत् परिणामित्वरूपम् उपादानत्वं वक्तुं शक्यते वा? तत्र अन्यः कश्चित् दोषो भवति। सः कः दोषः इत्युक्ते ब्रह्मणः अवयवाः न सन्ति, कूटस्थनित्यत्वं वर्तते इति कृत्वा परिणाम्युपादानत्वं वक्तुं न शक्यते। किन्तु तद्विषये किमपि अनुक्त्वा पूर्वपक्षी किञ्चित् पृष्टस्य प्रश्नस्य समाधानं वक्तुम् इच्छति। ब्रह्मणः उपादानत्वं वर्तते, किन्तु तद् उपादानत्वं विशिष्टनिष्ठं परिणामित्वम् इति वक्तुं शक्यते वा? माया विशिष्टस्य उपादानत्वं सम्भवति वा इत्युक्ते अन्यः दोषः। माया विशिष्टस्य उपादानत्वं स्वीक्रियते चेत् कः क्लेशः? माया विशिष्टस्य कल्पितत्वं खलु वर्तते। माया विशिष्टस्य कल्पितत्वं वर्तते इत्युक्ते मिथ्यात्वमेव वर्तते। यस्य मिथ्यात्वं तस्य अधिष्ठानत्वं न सम्भवति। पश्यन्तु, अनेन क्रमेण सः प्रश्नं योजयति। उपादानत्वं न तावत् विशिष्टनिष्ठं परिणामित्वम् आध्यासिकसम्बन्धस्य अतन्त्रतापत्तेः प्रमुखः दोषः स एव। आध्यासिकसम्बन्धः वक्तव्यः चेत् अधिष्ठानस्य सत्यत्वं वक्तव्यम्, आरोप्यस्य मिथ्यात्वं वक्तव्यम्। अनयोः आध्यासिकसम्बन्धो भवति। इदानीं प्रपञ्चस्य मिथ्यात्वं वर्तते, आरोपितत्वं वर्तते इति अस्तु नाम, किन्तु माया विशिष्टस्य अधिष्ठानत्वं वक्तुं न शक्यते। यतोहि माया विशिष्टस्य कल्पितत्वेन मिथ्यात्वात् मिथ्याभूतस्य पदार्थस्य अधिष्ठानत्वं न युज्यते। तर्हि द्वयोरपि मिथ्यात्वमस्ति चेत् आध्यासिकतादात्म्यं सम्बन्धः तत्र वक्तुमेव न शक्यते। तर्हि विशिष्टस्य परिणामित्वरूपम् उपादानत्वमस्ति इति यदि त्वया उच्यते तर्हि आध्यासिकसम्बन्धस्य अतन्त्रतापत्तेः इति एकः दोषः भवति। किञ्च अपरोऽपि दोषः, अनादि पदार्थाः ये सन्ति अविद्यादयः, तान् प्रति ब्रह्मणा उपादानत्वमपि नास्ति। इदानीं ब्रह्मणः सर्वज्ञत्वं वर्तते इत्युक्ते सर्वप्रकाशकत्वं वर्तते इति वक्तव्यं खलु। तच्च ब्रह्मणः उपादानत्वमस्ति इति कृत्वा सम्भवति इति वदति चेत् अविद्यां प्रति ब्रह्मणः उपादानत्वमस्ति वा? नास्ति। कुतः नास्ति? अविद्यायाः अनादित्वं खलु स्वीकृतम्। तर्हि अनादिभूतायाः अविद्यायाः ब्रह्म उपादानं न भवति। तर्हि उपादानत्वमस्ति इति कृत्वा सर्वज्ञत्वमस्ति इति यदि उच्येत तर्हि अविद्यादिकं न भासयति इति कृत्वा सर्वज्ञत्वं नास्ति इति वक्तुं शक्यते। यत् प्रति उपादानं तत् प्रकाशयति इति अस्तु, किन्तु अविद्यायाः उपादानमेव न, तर्हि अविद्यां तु न प्रकाशयेत्, तर्हि सर्वज्ञत्वं नास्ति इति पुनरपि आक्षेपः। अनादि अविद्यादिकं प्रति तदभावाच्च उपादानत्व अभावाच्च अनादि अविद्यादिकं प्रति इत्यत्र अनादित्वं हेतुगर्भविशेषणं। यतः अविद्यायाः अनादित्वं वर्तते अत एव अनादि अविद्यां प्रति ब्रह्म उपादानं न भवति। तर्हि परिणाम्युपादानत्वं ब्रह्मणो नास्ति इति उच्यते। अस्तु, ब्रह्मणः उपादानत्वं वर्तते इत्युक्ते अधिष्ठानत्वं वर्तते इति स्वीकर्तुं शक्यते वा इति पूर्वपक्षी द्वितीयं विकल्पं करोति। उपादानत्वं किं रूपं? परिणामित्वरूपं वा अधिष्ठानत्वरूपं वा इति द्वेधा विकल्पः। परिणामित्वरूपस्य एतावता खण्डनं कृतं पूर्वपक्षिणा। इदानीं द्वितीयं, शुद्धनिष्ठम् अधिष्ठानत्वम् एव उपादानत्वं। शुद्धं चैतन्यम् उपादानम् इत्यस्य वाक्यस्य कोऽर्थः? शुद्धं चैतन्यम् अधिष्ठानम् इत्येव अर्थः। किन्तु क्लेशः कः इत्युक्ते शुद्धे शुद्धत्वादेव अधिष्ठानत्वं नास्ति, शुद्धस्य सर्वज्ञत्वं नास्ति, शुद्धस्य सर्वशक्तिमत्वं नास्ति, शुद्धस्य निर्गुणत्वं खलु वक्तव्यं, निर्धर्मकत्वं वक्तव्यं खलु। तर्हि तत्र अधिष्ठानत्वम् अस्ति इति वक्तुं न शक्यते, सर्वज्ञत्वम् अस्ति इति वक्तुं न शक्यते, सर्वशक्तित्वम् अस्ति इति वक्तुं न शक्यते। कोऽपि धर्मः शुद्धे नास्ति। भवान् कथं वक्तुं शक्नोति शुद्धनिष्ठम् अधिष्ठानत्वमेव उपादानत्वं भवतु इति वक्तुमेव न शक्यते। इति आशयेन
अग्रिमा पंक्तिर्वर्तते। नापि शुद्धं निष्ठम् अधिष्ठानत्वं शुद्धस्य सर्वज्ञत्व सर्वशक्तित्वादेः अभावात् इति चेत्। इदानीं पश्यन्तु, सर्वम् अपि प्रसङ्गं क्रमेण पठामि मिलित्वा। मध्ये एका शङ्का अस्ति, तस्याः शङ्कायाः पूर्वपक्षिणा समाधानं क्रियते। प्रत्येकं पंक्तौ तत्र प्रत्येकस्यां पंक्तौ का संगतिः इति सम्यक् स्मर्तव्या। ननु जीवचैतन्यस्य असंगत्वे ब्रह्मचैतन्यं सुतराम् असंगम्, तथा च मायोपाधिक विषयोपरागत्वात् स्वतः सार्वज्ञं न स्यात्, न च ब्रह्म सर्वोपादानत्वाद् उपाधिं विनैव स्वस्वरूपवत् स्वाभिन्नं जगत् अवभासयति इति वाच्यम्। उपादानत्वं न तावत् विशिष्टनिष्ठं परिणामित्वम् आध्यासिक संबंधस्य अतंत्रतापत्तेः अनाद्यविद्यादिकं प्रति तदभावाच्च। नापि शुद्धनिष्ठम् अधिष्ठानत्वं शुद्धस्य सर्वज्ञत्व सर्वशक्तित्वादेः अभावात् इति चेत्। एतावत्पर्यन्तं प्रश्नः। प्रश्नकर्त्रा कथम् आरब्धम्? शुद्ध चैतन्यं सुतराम् असंगम् इति आरब्धम्। अतः माया प्रयुक्तः मायोपाधिकः एव विषयोपरागः वक्तव्यः, स्वतः सार्वज्ञं नास्ति इति तेन आरब्धमासीत्। तत्र अर्धांशः अस्माभिः अङ्गीक्रियते। किमित्युक्ते ब्रह्म असंगम् इति सत्यमेव। ब्रह्मणः सुतराम् असंगत्वं वर्तते इति त्वया यदुक्तं खलु, तन्मया अङ्गीक्रियते। किन्तु पश्यन्तु, यत्र वास्तविकः सम्बन्धो नास्ति तत्र खलु मायया आध्यासिकः सम्बन्धः सम्पादनीयः अस्ति। यत्र वास्तविकः सम्बन्धो नास्ति तत्रैव मायया आध्यासिकः सम्बन्धः सम्पादनीयः अस्ति। इदं यद् उत्तरमस्ति तत् किञ्चित् क्लिष्टमस्ति, यतोहि पङ्क्तिं दृष्ट्वा भ्रमस्य सम्भावना अस्ति। पङ्क्तिं पश्यतु कीदृशी अस्ति। ब्रह्मणः असङ्गत्वे अपि सर्वेषां तत्र अध्यासेन मायोपाधिं विनैव तस्य सर्वप्रकाशकतया सार्वज्ञोपपत्तेः अत्यन्तं गूढः अर्थः अस्याः पंक्तेः वर्तते। ब्रह्मणः असंगत्वं वर्तते इत्ययम् अंशस्तु अङ्गीकृतः, तथापि तत्रैव सर्वेषाम् अध्यासः अस्ति इत्यपि अङ्गीकर्तव्यम्। यद्यपि ब्रह्मणः असंगत्वं वर्तते तथापि तत्रैव सर्वेषां विषयाणाम् अध्यासो वर्तते। इदं कथं निरूपणीयम् इत्युक्ते असंगत्वम् इत्युक्ते वस्तुतः सम्बन्धो नास्ति, वास्तविकः सम्बन्धो नास्ति इत्येतावानेव अर्थः। ब्रह्मणः असंगत्वं वर्तते इत्युक्ते ब्रह्मणः केनचित् सह वास्तविकः सम्बन्धो नास्ति। तस्मिन्नेव ब्रह्मणि अध्यासः सर्वेषां पदार्थानां वर्तते एव। तर्हि मायोपाधिं विना अपि सर्वोपि विषयः ब्रह्मणि अध्यस्तो वर्तते। पश्यन्तु, इदानीं मायां विनापि इत्यस्य कथम् अर्थः वक्तव्यः इति सम्यक् अवगच्छन्तु। ब्रह्मणः उपादानत्वसिद्ध्यर्थं माया अपेक्षिता। ब्रह्मणः उपादानत्वसिद्ध्यर्थं माया अपेक्षिता। यथा अस्माभिः प्रतिकर्म व्यवस्थोपपादनावसरे विषयोपरागार्थम् अंतःकरणवृत्तिः अपेक्षिता इति उच्यते, तद्वत् ब्रह्मणः विषयोपरागार्थं माया नापेक्षिता। ब्रह्मणः उपादानत्वसिद्ध्यर्थं माया अपेक्षिता। तावता किमागतं? मायया विषयः सर्वोऽपि ब्रह्मणि अध्यस्तो वर्तते इति आगतम्। इदानीं ब्रह्मणः विषयोपरागार्थं मायायाः का अपेक्षा? ब्रह्मणः उपादानत्वसिद्ध्यर्थं माया अपेक्षिता चेदपि ब्रह्मणः विषयोपरागार्थं माया नापेक्षिता। अतः ब्रह्म स्वतः विषयेण सह सज्यते, अनन्तरं तस्य प्रकाशस्वरूपत्वं तु वर्तते, तर्हि स्वसम्बद्धं सर्वं प्रकाशयति। अतः स्वत एव सार्वज्ञम् उपपद्यते इति आशयः। मायां विनापि सर्वज्ञत्वम् उपपादयितुं शक्यते, इदं न उपपादयितुं शक्यते। उपादानत्वनिर्वाहार्थं माया अपेक्षिता, सर्वज्ञत्वनिर्वाहार्थं माया नापेक्षिता इति अस्मिन् स्थले सिद्धिकारैः समाधानम् उक्तमस्ति। अन्यत्र तु समानः प्रश्नः कस्मिंश्चित् प्रकरणे अस्ति, तत्र प्रकारान्तरेणापि समाधानम् उक्तमस्ति। ब्रह्मणः स्वतः सर्वज्ञत्वं नास्ति चेत् कापि हानिर्नास्ति, माया प्रयुक्तं सर्वज्ञत्वम् इत्यपि
स्वीकृतम् एव अस्ति। चित्सुखाचार्याणां कारिकाम् एकाम् उक्त्वा सिद्धिकारैः सः पक्षः अपि समर्थितः। इत्युक्ते मायां विनापि सर्वज्ञत्व समर्थनं कर्तव्यं चेत् इत्थं क्रियताम्। अन्यथा मायोपाधिकं सर्वज्ञत्वम् इति निरूपणीयं चेत् एका कारिका अस्ति, अहं केवलं शब्दशः अनुवादं करोमि। स्वरूपतः प्रमाणैर्वा सर्वज्ञत्वं द्विधा स्थितं, तच्चोभयं विना अविद्या संबंधं नैव सिद्ध्यति इति सिद्धौ उदाहृता एव कारिका वस्तुतः चित्सुख्यां वर्तते। स्वरूपतः सर्वज्ञत्वं वा वक्तव्यं, प्रमाणैः सर्वज्ञत्वं वा वक्तव्यं, द्वेधा सर्वज्ञत्वं वक्तुं शक्यते। किन्तु उभयमपि अविद्या संबंधं विना नैव निरूपयितुं शक्यते। यतोहि स्वरूपतः सर्वज्ञत्वम् इत्युक्ते प्रमाणतः सर्वज्ञत्वम् इत्युक्ते प्रमाण व्यापार द्वारा क्रमेण सर्वं जानाति चेत् प्रमाणैः सर्वज्ञत्वम् इति। स्वरूपतः इत्युक्ते प्रमाण व्यापारं विनैव स्वाध्यस्थं सर्वं भासयति इति वक्तव्यं। किन्तु सर्वं जानाति इति वक्तव्यं चेत् सर्वम् इति यः पदार्थः सः आविद्यकः खलु। तर्हि अविद्या सम्बन्धं विना सर्वं जानाति इति कथं वक्तुं शक्यते। अतः द्विविधम् अपि सर्वज्ञत्वम् अविद्या सम्बन्धं विना नैव घटते इति सिद्धिकारैः अन्यत्रापि उक्तमस्ति। अतः अयमेव एकः निर्णयः इति न, स्वतः सर्वज्ञत्व निरूपणार्थम् आग्रहः अस्ति चेत् इत्थं निरूपणं कर्तव्यम्। अन्यथा मायोपाधिकं सर्वज्ञत्वम् अस्ति इति उच्यते चेदपि कापि हानिर्नास्ति इति अत्र जातम्। ब्रह्मणः असङ्गत्वेपि सर्वेषां तत्र अध्यासेन मायोपाधिं विनैव, अध्यासार्थं माया अपेक्षिता, विषयोपरागार्थं माया नापेक्षिता इति स्मरन्तु, अन्यथा पङ्क्तिसमन्वयो न भवति। ब्रह्मणः असङ्गत्वे अपि सर्वेषां तत्र अध्यासेन मायोपाधिं विनैव तस्य ब्रह्मणः सर्वप्रकाशकतया सार्वज्ञोपपत्तेः इति। यत्तु तेन उक्तम् अधिष्ठानत्वरूपम् उपादानत्वं ब्रह्मणो न संभवति, ब्रह्मणि सर्वज्ञत्वं नास्ति, सर्वशक्तित्वं नास्ति, शुद्धे ब्रह्मणि इदं सर्वं नास्ति इति उक्तं, तस्य परिहारः इतः परं क्रियते। न च शुद्धनिष्ठम् अधिष्ठानत्वं न च शुद्धनिष्ठम् अधिष्ठानत्वं न उपादानत्वं सार्वज्ञाभावात् इति उक्तम् इति न च वाच्यं। पश्यन्तु किं जातं, तेन अनुमानं कृतमासीत् शुद्धनिष्ठम् अधिष्ठानत्वं न उपादानत्वं सर्वज्ञत्वाभावात् इति। हेतुः कः? सर्वज्ञत्वं नास्ति खलु इति हेतुरुक्तः आसीत्। सः हेतुरसिद्धः इति उच्यते। कुतः? सर्वज्ञत्वं नास्ति इति कथम्? अविद्याकल्पितं सर्वज्ञत्वं सर्वशक्तित्वं शुद्धेपि भवितुमर्हति। ब्रह्म शुद्धं ब्रह्म वर्तते, निर्धर्मकं ब्रह्म वर्तते इत्यस्य कोर् कः आशयः? ब्रह्मणः निर्गुणत्वं वा निर्धर्मकत्वं वा इत्यस्य कः आशयः? स्वसमानसत्ताकधर्मरहितत्वम् इत्येव आशयः। अविद्याकल्पिताः अनेके पदार्थाः शुद्धे ब्रह्मणि अङ्गीक्रियन्ते चेत् दोषो नास्ति। तत्र अनुपलब्धिपरिच्छेदे परिभाषायाम् एका समीचीना कारिका अस्ति। का कारिका इत्युक्ते अक्षमा भवतः केयं साधकत्व प्रकल्पने किं न पश्यसि संसारं तत्रैव अज्ञानकल्पितम्। तत्र कीदृशः प्रश्नः इत्युक्ते जगत्कारणत्वं ब्रह्मणि स्वीक्रियते चेत् ब्रह्मणः शुद्धत्वं न स्यात्। भवान् वदति ब्रह्म निर्धर्मकं, पुनः वदति ब्रह्मणि जगत्कारणत्वं वर्तते, विरुद्धं किल उच्यते इति प्रश्नकर्तुः आशयः। समाधानं किं? भो जगत्कारणत्वं वर्तते इति भवान् प्रश्नं करोति, जगदेव तत्र वर्तते इति मया प्राग् उक्तं, जगदेव ब्रह्मणि वर्तते इति उक्तं, तत्र भवता प्रश्नः न क्रियते। जगत् कारणत्वम् अस्ति इति उक्तं चेत् अक्षमा प्रदर्श्यते। तत् कथम्? अक्षमा भवतः केयं साधकत्व प्रकल्पने किं न पश्यसि संसारं तत्रैव अज्ञानकल्पितं। वो ब्रह्मणि अज्ञानकल्पिता संसारः अस्ति, तद्वत् अज्ञानकल्पितं जगत् कारणत्वमपि अस्ति। तत्र किञ्चित् क्षमा भवता प्रदर्शनीया इति आशयः अस्ति। तद्वत् अत्रापि तदेव समाधानम्। अविद्याकल्पितानां सर्वज्ञत्वादीनां शुद्धे सत्वात्। शुद्धस्य शुद्धत्वं कदा हीयेत? यदि वास्तविकः कोऽपि धर्मः तत्र स्वीक्रियेत। अविद्याकल्पितं सर्वज्ञत्वं वा जगत्कारणत्वं वा ब्रह्मणि स्वीक्रियते चेत् शुद्धत्वहानिर्नास्ति। तदेव अग्रे वदन्ति, अन्यथा तेषां तटस्थलक्षणत्वमपि न स्यात्। ब्रह्मणः तटस्थलक्षणं किम् इत्युक्ते जगत्कारणत्वम् इति उच्यते खलु।
जगत्कारणत्वं शुद्धे नास्त्येव चेत् तटस्थलक्षणं भवति वा? लक्ष्ये विद्यमानः धर्मः खलु लक्षणमिति वक्तव्यं। तर्हि जगत्कारणत्वस्य तटस्थलक्षणत्वं वक्तव्यं चेत् जगत्कारणत्वेन ब्रह्मणि भवितव्यम्। अविद्याकल्पितं जगत्कारणत्वं ब्रह्मणि अस्ति, अतः शुद्धत्वहानिर्नास्ति इति अस्य प्रश्नस्य समाधानं जातम्। इदानीम् अन्यः एकः प्रश्नः, ननु आवरण अभिभवार्थत्वपक्षो न युक्तः। आवरणाभिभवार्था वृत्तिः इति एकः पक्षः खलु, तस्मिन् पक्षे कश्चित् दोषः उच्यते। कुतः इत्युक्ते विवर्ता आचार्य आचार्य अत्र निर्णयः कः भवति? अविद्याकल्पितात् सर्वज्ञत्वम् अविद्याकल्पितम् अस्ति, नाम अविद्या विशिष्ट चैतन्यस्य एव सर्वज्ञत्वम् अस्ति सिद्धान्ते। एवं तटस्थलक्षणं जगत्कारणत्वम् अपि अविद्या विशिष्ट चैतन्यस्य एव भवति। अयमेव निर्णयः। यतोहि तटस्थलक्षणं खलु, यावल्लक्षकालम् अवस्थितिर्नापेक्षिता, यावल्लक्षकालं तु सत्यत्वं ज्ञानत्वम् इत्येव, जगत्कारणत्वं तु अविद्याकल्पितमेव। अस्तु, इदानीम् अग्रिमः प्रश्नः, ननु आवरणाभिभवार्थत्वपक्षो न युक्तः इति। कुतः? विवर्ताधिष्ठानस्य चिन्मात्रस्य अज्ञानादि साक्षित्वेन सदा प्रकाशनात्। भोः, ब्रह्मचैतन्यं सर्वदा प्रकाशते न वा? स्वप्रकाशं चैतन्यं सर्वदा साक्षी सर्वदा भासते इत्येव खलु। पश्यन्तु, विवर्ताधिष्ठानं यत् चिन्मात्रं वर्तते तदेव अज्ञानादि साक्षी च वर्तते, तत् सर्वदा प्रकाशते इत्येव वक्तव्यं। कदाचित् न प्रकाशते इति अस्ति वा? ब्रह्मचैतन्यं सर्वदा प्रकाशते इत्येव खलु वेदान्तिनां सिद्धान्तः। आवरणमेव नास्ति, आवरणस्य अभिभवार्थं वृत्तिः किमर्थं स्वीकर्तव्या? चैतन्यं साक्षिरूपं चैतन्यं सर्वदा भासते, अज्ञानादि साक्षिरूपं चैतन्यं सर्वदा भासते। सर्वदा भासते चेत् आवरणं तत्र नास्ति एव। आवरणं नास्ति चेत् आवरण अभिभवार्था वृत्तिः किमर्थम् अपेक्षिता इति प्रश्नकर्तुः आशयः। पुनरपि अत्र इदं सम्यक् ज्ञातव्यं, चैतन्य आवरणं नास्ति चेत् अन्यत्र आवरणं भवतु इति वक्तुं शक्यते वा? चिन्मात्रम् अज्ञानादि साक्षी सर्वदा प्रकाशते, अत्र कोऽपि विरोधो नास्ति। सर्वदा प्रकाशते चेत् तत्र आवरणं नास्ति इत्यपि अङ्गीकर्तव्यम्, अङ्गीकृतम्। तर्हि अन्यत्र कुत्रचित् आवरणमस्ति वा? अज्ञानकल्पिते जडे वस्तुनि कुत्रचित् आवरणं कल्प्यते, तत्र आवरणभङ्गार्थं वृत्तिरपेक्षिता इति वक्तुं शक्यते वा इत्युक्ते इत्यपि वक्तुं न शक्यते। जडे आवरणं कल्पयित्वा किं प्रयोजनमस्ति? इदमस्माभिः प्रागपि दृष्टम्। आवरणं कुत्र कल्पनीयं? यत्र आवरणं कल्पयित्वा किञ्चित् प्रयोजनमस्ति। जडस्य तु जडत्वादेव प्रकाशो नास्ति। आवरणं कुत्र कल्पनीयम्? आवरणं नास्ति चेत् प्रकाशेत यत्, तत्र आवरणं कल्पनीयं खलु। प्रसक्तप्रकाशे आवरणं कल्पनीयं, तदानीमेव आवरणकृत्यं लभ्यते। जडे पदार्थे आवरणं कल्पयित्वा किं प्रयोजनमस्ति? तर्हि इदानीं पूर्वपक्षिणाम् आशयः कः? चैतन्ये आवरणं नास्ति, चैतन्यं सर्वदा प्रकाशते। जडे आवरणं नास्ति इति त्वया स्वयमेव अङ्गीकृतमस्ति। तर्हि आवरणमेव नास्ति चेत् आवरण अभिभवार्था वृत्तिः कुतः इति प्रश्नः। पश्यन्तु, पङ्क्तिं पठामि। ननु आवरण अभिभवार्थत्वपक्षो न युक्तः, विवर्ताधिष्ठानस्य चिन्मात्रस्य अज्ञानादि साक्षित्वेन सदा प्रकाशनात् अन्यस्य अज्ञानकल्पितस्य आवरणस्य अभावात्। अज्ञानकल्पितस्य कस्यचित् आवरणं वर्तते वा? तादृशस्य आवरणस्य अभावः एव अस्माकं मते वर्तते। तर्हि प्रश्नः कः? वृत्तेः का अपेक्षा? आवरण अभिभवार्था वृत्तिः इति पक्षे अयं दोषः अस्ति। आवरणमेव नास्ति तर्हि किमर्थं वृत्तिः? तत्र उच्यते, पुनरपि अर्धांशः अङ्गीक्रियते। किम्? अज्ञानादि साक्षित्वेन चिन्मात्रं सर्वदा भासते, इदं तु अङ्गीक्रियते एव, किन्तु तावथा आवरणं नास्ति इति भवता उच्यते खलु। तत्र किञ्चित् स्वकीयः अनुभवः चिन्त्यताम्। स्वकीयः अनुभवः ज्ञातव्यः भो। स्वप्रकाशम् इत्यस्मिन् अंशे संशयो नास्ति अस्माकं, किन्तु
यादृशम् आत्मतत्त्वं श्रुत्या निरूपितं तादृशम् आत्मतत्त्वं प्रकाशते वा इति किञ्चित् चिन्तनीयम्। आत्मतत्त्वं कीदृशमस्ति इति श्रुत्या उक्तं यो अशनाया पिपासे शोकं मोहं जरां मृत्युम् अत्येति इति उक्तम्। इमे सर्वेपि अंशाः भासन्ते वा? स्वकीयः अनुभवः आलोचनीयः। चैतन्यं स्वप्रकाशमेव, किन्तु तावता एतत् सर्वं प्रतीयते वा? आत्मनि अशनाया पिपासा च नास्ति, शोको नास्ति, मोहो नास्ति इति प्रतीयते वा? न प्रतीयते खलु। तर्हि अन्या गतिर्नास्ति, तदंशेन आवरणं वर्तते इति अवश्यं स्वीकर्तव्यमस्ति। इदं केवलं वेदान्तिना स्वीकर्तव्यमिति नास्ति, पूर्वपक्षिभिरपि अवश्यं स्वीकर्तव्यम्। श्रुत्या यादृशम् आत्मतत्त्वम् उच्यते तादृशं तेषां मतेपि आत्मा स्वप्रकाशः एव। द्वैतिनां माध्वानां मतेपि आत्मनः स्वप्रकाशत्वम् अस्ति एव। आत्मनः स्वप्रकाशत्वम् अस्ति इत्येतावता एते सर्वेपि आत्मधर्मत्वेन परिगणिताः ये सन्ति ते सर्वेपि भासन्ते इति तैः स्वीक्रियते वा? अन्या गतिर्नास्ति इति कृत्वा ते सर्वेपि अंशाः आवृताः इति अवश्यं स्वीकर्तव्यम् आपतति। गत्यभावात्, गत्यन्तरं नास्ति। तदेव अत्र उत्तरम् उच्यते। पश्यन्तु, ननु आवरण अभिभवार्थत्वपक्षो न युक्तः विवर्ताधिष्ठानस्य चिन्मात्रस्य अज्ञानादि साक्षित्वेन सदा प्रकाशनात् अन्यस्य अज्ञान कल्पितस्य आवरणस्य अभावात् इति चेत् न। अज्ञानादि साक्षित्वेन स्वप्रकाशे अपि अशनायाद्यतीतत्वादिना प्रकाशाभावात् आवरणस्य आवश्यकत्वात् आवरणम् आवश्यकम्। कुतः? यादृशम् आत्मतत्त्वं निरूपितम् अस्ति, अशनायाद्यतीतम् आत्मतत्त्वं निरूपितम् अस्ति, तादृशम् आत्मतत्त्वं न ज्ञायते खलु। तर्हि आवृतम् इति स्वीकर्तव्यम्। तत्र अस्माकं पुस्तके फुल स्टॉप नास्ति, भवन्तः योजयन्तु। यदि भवतां पुस्तकेपि तथा अस्ति तर्हि अज्ञानादि साक्षित्वेन स्वप्रकाशे अपि अशनायाद्यतीतत्वादिना प्रकाशाभावात् आवरणस्य आवश्यकत्वात् इति एकः विचारः जातः। इदानीं अन्यादृशः विचारः, अन्यः प्रश्नः। कः प्रश्नः इत्युक्ते आवरणं विषयगतं वा प्रमातृगतं वा इति एकः प्रश्नः क्रियते। प्रमात्रवच्छेदेन आवरणं वर्तते वा विषयावच्छेदेन आवरणं वर्तते वा इति प्रश्नः। नाम अयं बेसिक् प्रश्नः। प्रश्नकरणावसरे अन्या काचित् शैली आदृता वर्तते पूर्वपक्षिभिः। पश्यन्तु, ननु अज्ञानस्य नयनपटलवत् पुंगतत्वे चैत्रस्य अज्ञाननाशेपि मैत्रस्य तदनाशात् अप्रकाशो युक्तः। नयनपटलम् इत्युक्ते नयनं किञ्चित् आच्छादितं वर्तते केनचित् पटेन। तर्हि यस्य आच्छादितं वर्तते सः द्रष्टुं न शक्नोति, अन्यः द्रष्टुं शक्नोति। नयनपटलम् अथवा सर्वेषां तत्र चक्षुंषि आच्छादितानि चेत् यस्य नयनपटलं निवृत्तं तेन पुरोवर्ति वस्तु द्रष्टुं शक्यते, अन्येन न द्रष्टुं शक्यते इति तत्र दृष्टान्तभागः। प्रकृते किमस्ति? अज्ञानं यदि पुंगतम् इत्युक्ते प्रमातृगतं, पुंगतम् इत्युक्ते प्रमातृगतं, प्रमातृगतम् अज्ञानं वर्तते चेत् चैत्रस्य अज्ञानं नष्टं चेत् मैत्रस्य अज्ञानं न नष्टम् इति कृत्वा चैत्रः घटः जानाति चेत् मैत्रः अपि घटं जानीयात् इति, चैत्रः घटं जानाति चेत् मैत्रोऽपि घटं जानीयात् इति नास्ति। यतोहि चैत्रनिष्ठम् अज्ञानं निवृत्तमस्ति। सम्यक् अज्ञानस्य प्रमातृगतत्वं वर्तते चेत् चैत्रस्य अज्ञाननाशो भवति चेत् चैत्रः घटं पश्यति। मैत्रस्य तु अज्ञानं न नष्टं वर्तते, तर्हि मैत्रस्य घटप्रकाशो न भवति, मैत्रेण घटः द्रष्टुं न शक्यते। इदं तु सम्यक्, किन्तु अज्ञानं विषयगतं चेत् क्लेशः। अज्ञानं विषयगतं चेत् चैत्रस्य ज्ञानेन घटगतम् अज्ञानं निवृत्तं चेत् इदानीम् अज्ञानं तु घटगतम् अज्ञानं निवृत्तं खलु, तर्हि सर्वेण अपि घटः ज्ञातुं शक्येत। इदं सम्यक् अभविष्यत्। एकेन अद्वैतसिद्धिः पठ्यते चेत् सर्वैः ज्ञातुं शक्येत, किन्तु तथा नास्ति, भगवता तन्न कृतमस्ति। तर्हि प्रश्नः अयमेव, अज्ञानं विषयगतम् इत्युक्ते क्लेशः अस्ति। चैत्रस्य घटविषयिणी वृत्तिर्जाता, तया वृत्त्या घटगतम् अज्ञानं निवृत्तं चेत् इतः परं घटविषयकम् अज्ञानं नास्ति एव।
तर्हि मैत्रेणापि घटः ज्ञातुं शक्यते प्रयत्नं विनैव अनायासेन इति आक्षेपकर्तुः आशयः। पश्यन्तु, ननु अज्ञानस्य नयनपटलवत् पुङ्गतत्वे चैत्रस्य अज्ञाननाशे अपि मैत्रस्य तदनाशात्, मैत्रस्य अज्ञानं न नष्टमिति कृत्वा मैत्रस्य तदनाशात् अप्रकाशो युक्तः। मैत्रेण घटः ज्ञातुं न शक्यते इति सम्यक्, किन्तु क्लेशः अस्ति। कः? विषयगतत्वे तु, अज्ञानस्य विषयगतत्वे तु इति दूरे सम्बन्धः। अज्ञानस्य विषयगतत्वे तु चैत्रार्जितया वृत्त्या अज्ञाने दीपेन तमसि इव नाशिते। पश्यन्तु, कस्मिंश्चित् प्रकोष्ठे तमः वर्तते, तत्र चैत्रः दीपं नयति। इदानीं दीपेन तमः निवृत्तम्, इतः परं किं चैत्रेण एव द्रष्टुं शक्यते वा? सर्वोऽपि द्रष्टुं, यद्यपि दीपः चैत्रेण आनीतः, किन्तु दीपेन तमः निवृत्तं चेत् सर्वोऽपि तत्रत्यं घटपटादिकं द्रष्टुं शक्नोति। तद्वत् चैत्रेण इदानीं वृत्तिरूपं ज्ञानम् अर्जितम् अस्ति। चैत्रार्जितया वृत्त्या अज्ञानं निवृत्तं चेत् इदानीं मैत्रेण किमपि कर्तव्यं नास्ति, मैत्रस्य अनायासेन प्रकाशो भवेत् इति प्रश्नः। कुत्र गतम्? विषयगतत्वे तु चैत्रार्जितया वृत्त्या अज्ञाने दीपेन तमसि इव नाशिते। दीपेन तमसि इव अज्ञाने नाशिते। केन नाशिते? चैत्रार्जितया वृत्त्या अज्ञाने नाशिते। मैत्रस्यापि प्रकाशः स्यात् इति प्रश्नः। इति चेत् न। भोः, यादृशः अनुभवः तदनुसारेण प्रक्रियाः कल्पनीयाः। तत्र नियमः अस्ति, आरोपे सति निमित्तानुसरणं, न तु निमित्तमस्ति इत्यारोपः। इदानीं विपरीतं, निमित्तमस्ति इति कृत्वा आरोपः कृतः, एवं खलु भवेत्? तथा न भवति। अनुभवः आलोच्यतां, चैत्रेण दृश्यते चेत् मया दृश्यते वा? न दृश्यते। तर्हि तदनुसारेण एव प्रक्रिया कल्पनीया। आरोपे सति निमित्तानुसरणम्, अस्माकं कीदृशः अनुभवः तदनुसारेण निमित्तं किमस्ति इति कल्पनीयं, न तु निमित्तमस्ति इति कृत्वा आरोपोऽपि तादृशो भवतु, अनुभवोऽपि परिवर्तनीयः इति। तथा न, अनुभवानुसारेण प्रक्रिया कल्पनीया इत्येव अत्र समाधानमस्ति। इति चेत् न। चैत्रावरणशक्तेरेव अज्ञानगतायाः चैत्रार्जितया वृत्त्या नाशितत्वेन सः पश्यति, न मैत्रः पश्यति। भोः, अज्ञानं विषयगतं चेदपि तत्र अस्माभिः प्रक्रिया इतः परं कल्पनीया। यतोहि चैत्रेण घटः दृश्यते इत्येतावता मैत्रेण द्रष्टुं न शक्यते इति अनुभवसिद्धः वर्तते अयम् अंशः। तर्हि अनुभवानुसारेण प्रक्रिया कल्पनीया इति कृत्वा मया किं क्रियते? नाना आवरणशक्तयः तत्र विषयगत अज्ञानेऽपि वर्तन्ते। इदानीं चैत्रेण वृत्तिः अर्जिता चेत् काचित् चैत्रप्रतियोगिक आवरणशक्ति, चैत्रगत नाम चैत्रसम्बन्धि आवरणशक्तिविशिष्टम् अज्ञानं नश्यति, मैत्रप्रतियोगिक आवरणशक्तिर्न नश्यति। तर्हि इदानीं मया किं कल्पनीयमस्ति? आवरणशक्तीनां द्रष्टृविषयभेदाभ्यां भिन्नत्वात् इदं मया एतादृशस्थले कल्पनीयमस्ति। आवरणशक्तयः नाना सन्ति, तासां भेदो वर्तते। किं प्रयुक्तः भेदः? द्रष्टा भिद्यते चेदपि आवरणशक्तिर्भिद्यते, विषयः भिद्यते चेदपि आवरणशक्तिर्भिद्यते। सम्यक् चैत्रः मैत्रश्च द्रष्टृत्वेन विवक्षितौ, विषयस्तु प्रकृते एकः, किन्तु विषयभेदेनापि इदानीं चैत्रः घटं जानाति चेत् चैत्रः तया एव वृत्त्या पटं न ज्ञातुं शक्नोति, यतोहि तत्र आवरणशक्तिरन्या, अत्र आवरणशक्तिरन्या। तर्हि प्रमातृगतम् अज्ञानमित्यपि सम्यक्, विषयगतम् अज्ञानमित्यपि सम्यक्, किन्तु आवरणशक्तीनां द्रष्टृविषयभेदाभ्यां भेदम् अभ्युपगत्य अनुभवानुसारेण प्रक्रिया कल्पनीया। पश्यन्तु, चैत्र आवरणशक्तेः, चैत्रस्य आवरणशक्तिः, चैत्रस्य इत्युक्ते चैत्रप्रतियोगिक आवरणशक्तेः एव अज्ञानगतायाः चैत्रार्जितवृत्त्या नाशितत्वेन सः पश्यति। चैत्रार्जितया वृत्त्या चैत्रगत आवरणशक्तिमदज्ञानं नश्यति, अतः स एव पश्यति, न मैत्रः। यतोहि मैत्रप्रतियोगिक आवरणशक्तिः न नष्टा। मैत्रप्रतियोगिक आवरणशक्तेः नाशः वक्तव्यः चेत् मैत्रेण तद्विषयिणी वृत्तिः अर्जनीया वर्तते। अनायासेन मैत्रः पश्यति इति नास्ति।
न मैत्रः तत्प्रतियोगिक आवरणशक्तेः अनाशात्। अतः किं क्रियते एतादृशस्थले? आवरणशक्तीनां द्रष्टृविषयभेदाभ्यां भिन्नत्वात्। तमः तु न प्रकृते उदाहर्तव्यम्। कुतः? तमस्तु न तथा। तमः तमसः तादृशं वैलक्षण्यं नास्ति। एकेनापि दीपः आनीतः चेत् सर्वेषां कृते तमः नष्टमेव। अस्य कृते एव तमः नष्टम्, अन्यस्य कृते न नष्टमिति न। यतोहि अनुभवानुसारेण प्रक्रिया खलु। तर्हि तत्र अनुभवः अस्ति। एकेन दीपः आनीतः चेत् सर्वेषां कृते तमः नश्यत्येव। किन्तु ज्ञानस्थले अज्ञानस्थले वा तथा नास्ति। मया वृत्तिः सम्पादिता चेत् मदीयम् अज्ञानमेव निवर्तते। मदीयम् अज्ञानं निवर्तते इत्युक्ते मदीयम् आवरणशक्तिमदज्ञानं निवर्तते, न तु अन्यदीयम् इति ज्ञातव्यम्। तमस्तु न तथा। अस्माकं पुस्तके तमस्तु इत्यनन्तरम् एकं कॉमा अस्ति, तस्य कापि अपेक्षा नास्ति। तमस्तु न तथा इति एकानीतप्रदीपेनापि अन्यान् प्रति प्रकाशो युज्यते। दृष्टान्ते तु सम्यक्, दार्ष्टान्तिके तु इयं प्रक्रिया न युज्यते। तर्हि एवं रूपेण यदि आवरणशक्तीनां द्रष्टृविषयभेदाभ्यां भेदः अभ्युपगम्यते तर्हि अग्रिमः अपि आक्षेपः एतेनैव हेतुना वारयितुं शक्यते इति स्थितिः। पश्यन्तु, एतेन एकाज्ञानपक्षे शुक्तिज्ञानेन तदज्ञाननिवृत्तौ सद्यः एव मोक्षः स्यात्। पश्यन्तु, एकमेव अज्ञानम् इति कश्चित् पक्षः भोः, एकाज्ञानपक्षः। तर्हि इदानीं शुक्तिज्ञानेन अज्ञानं निवृत्तं चेत् इतः परम् अज्ञानं नास्ति इति कृत्वा मोक्ष एव स्यात् इति आपत्तिः। एकाज्ञानपक्षे शुक्तिज्ञानेन अज्ञाने निवृत्ते मोक्षः एव स्यात् इति एका आपत्तिर्वर्तते। सा आपत्तिः वारणीया। कथम् इत्युक्ते परिभाषायाम् एतादृशस्थले किम् उत्तरम् उक्तम् इति स्मरन्तु। तादृशम् उत्तरम् अत्रापि द्वितीय उत्तरत्वेन आगच्छति। आदौ एकं समाधानं, पश्चादन्यत् समाधानं। परिभाषायाम् एतादृशस्थले किम् उत्तरम् उक्तम् इत्युक्ते तादृशस्थले शुक्तिरूप्यस्य बाधो नास्ति, निवृत्तिमात्रं भवति। अज्ञानम् उपादानेन सह निवृत्तिर्नास्ति, अतः शुक्तिज्ञानेन अज्ञानं नैव निवृत्तं वर्तते। रूप्यस्य तु तत्र मुद्गरपातेन घटस्य नाशो भवति, किन्तु स्वरूपेण नाशः जातः चेदपि कारणात्मना अनुवर्तते। तद्वदेव शुक्तिरूप्यस्य स्वरूपेण नाशो भवति, उपादानकारणं तु अनुवर्तते। उपादानकारणं ब्रह्मसाक्षात्कारेण एव निवर्तते इति एकं समाधानं। तत्समाधानम् अत्रापि अस्ति, स्मृतमिति कृत्वा अधुना उक्तम्। इदानीं पश्यन्तु, प्रश्नः कः? एतेन एकाज्ञानपक्षे शुक्तिज्ञानेन तदज्ञाननिवृत्तौ सद्य एव मोक्षापातः अनिवृत्तौ। यदि न निवर्तते, शुक्तिज्ञानेन अज्ञानं निवर्तते न वा इति विकल्पः कर्तव्यः। शुक्तिज्ञानेन अज्ञानं निवर्तते चेत् तत्क्षणे एव मोक्षः स्यात् इति एका आपत्तिः। अज्ञानं न निवर्तते इति स्वीक्रियताम्। अज्ञानं न निवर्त्यते चेत् रूप्यादीनां प्रतीतिः अनुवर्तेत। यतोहि इदानीं बाधकज्ञाने अपि शुक्तिः अधिष्ठानं नैव भासेत, रूप्यमेव अनुवर्तेत, तस्य उपादानम् अनुवर्तते इति कृत्वा। इति अनिवृत्तौ रूप्यादेः सविलास अविद्या निवृत्तिरूप बाध अयोगः। बाधो न भवति, रूप्यस्य बाधो न भवति, उपादानेन सह नाशो न भवति इत्याशयः। सविलास अविद्या निवृत्तिरूप बाधः न युज्यते, बाध अयोगः इति एतेन निरस्तं। कुतः इत्युक्ते आवरणशक्तीनां नानात्वं स्वीक्रियतां तादृशस्थले अपि, अज्ञानस्य एकत्वेपि आवरणशक्तीनां नानात्वं स्वीकृत्य तत्रापि व्यवस्था कर्तुं शक्यते। पश्यन्तु कथम्। आवरणशक्तिनाशे अपि मूलाज्ञाननाशाभावेन सद्यो मोक्षाभावस्य उपपत्तेः इति दूरे अन्वयः। मूलाज्ञानं न नष्टं भोः, काचिदावरणशक्तिः नष्टा। काचिदावरणशक्तिः शुक्तिज्ञानेन नष्टा, मूलाज्ञानं तु अनुवर्तते, तत्तु ब्रह्मसाक्षात्कारेण एव निवर्तते। अतः शुक्तिज्ञानेन अज्ञाने निवृत्ते मोक्षः स्यात् खलु इति न प्रष्टव्यम्। आवरणशक्तिः काचिन्नष्टा इति। आवरणशक्तिनाशे अपि मूलाज्ञाननाश अभावेन सद्यो मोक्षाभावस्य मोक्षो न भवति, मोक्ष अभावः उपपादयितुं शक्यते इति। मोक्षाभावस्य उपपत्तेः रूप्यादौ सविलास शक्तिमदविद्या निवृत्तिरूप बाधस्य च उपपत्तेः। इदं किमित्युक्ते द्वितीयं समाधानम् अज्ञानानां भेदम् अभ्युपगम्य रूप्यस्य मूलाज्ञानकार्यत्वं मास्तु, स्थूलाज्ञानकार्यत्वं
क्रियते चेत् क्लेशो नास्ति। रूप्यादौ सविलासशक्तिमदविद्यानिवृत्तिरूपबाधस्य च उपपत्तेः तूलाज्ञानं निवर्तते इति स्वीकृत्य। यदि मूलाज्ञानकार्यत्वपक्षः वर्तते तर्हि परिभाषाकारैः यथा उक्तं तादृशस्थले रूप्यस्य बाधो नास्ति, निवृत्तिमात्रमस्ति इति स्वीक्रियताम्। अयम् अंशः अग्रेपि अस्ति। एतावत्पर्यन्तं किं जातं, पुनः मिलित्वा पङ्क्तिं पठामि। एतेन एकाज्ञानपक्षे शुक्तिज्ञानेन तदज्ञाननिवृत्तौ सद्य एव मोक्षापातः, अनिवृत्तौ रूप्यादेः सविलास अविद्यानिवृत्तिरूपबाध अयोगः इति निरस्तम् आवरणशक्तिनाशे अपि मूलाज्ञाननाशाभावेन सद्यो मोक्षाभावस्य कमा रूप्यादौ सविलासशक्तिमदविद्यानिवृत्तिरूपबाधस्य च उपपत्ते इति। एतदुपरि एव काचित् शङ्का अस्ति। एकाज्ञानपक्षम् अधिकृत्यैव अग्रे विचारः अनुवर्तते। तं विचारं श्वः पश्यामः। यदि केऽपि प्रश्नाः सन्ति तर्हि अवश्यं पृच्छन्तु। नास्ति? आम्। एवं तर्हि समापयामः। श्वः अग्रिमं भागं पश्यामः। मायाकल्पितमातृतामुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते